सुरासुर वन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सिद्धसुरासुर वन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् कणगमहामणिपूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं कणगमहामणिपूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं राक्षसोऽयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं राक्षसोऽयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् कुङ्कुमसन्दनलेपितलिङ्गं पङ्कजहार सुशोभितलिङ्गं कुङ्कुमसन्दनलेपितलिङ्गं पङ्कजहार सुशोभितलिङ्गम् सञ्जितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सञ्जितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् देवगणार्चितसेवितलिङ्गं पावय भक्तिप्रवेशलिङ्गं देवगणार्चितसेवितलिङ्गं पावयर्भक्तिप्रवेशलिङ्गम् दीनतरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं दीनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमोद्भवकारणलिङ्गं अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदरिद्रविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् सुरगुरुसुरवरपूजितलिङ्गं सुरवणपुष्प सदार्चितलिङ्गं सुरगुरुसुरवरपूजितलिङ्गं सुरवणपुष्प सदार्चितलिङ्गम् परात्परं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं परात्परं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति राजाधिराजाय प्रसज्य सागिने नमो वयं वै श्रवणाय कुर्महे समे कामां कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरो नमः अन्तच्छरति ते गुगायां विश्वमूर्तिषु त्वं यज्ञस्त्वं दम्बहारस्त्वं दम्बस्त्वं ब्रह्मस्त्वं प्रजापतिः त्वं तदा आपो ज्योतिरसो अमृतं ब्रह्म भूर्भुवस्सुवरापवम्
నగర్మణా న ప్రదయాదనేన త్యాగేనైకే అమృతత్వమానసో పరేణ నాగం దిదిగం గుగాయాం విప్రాజతే దత్తతయో విశంతి వేదాంత విజ్ఞాన సునిశ్చితాస్తా సన్యాస యోగాద్రదయత్ సత్వాః ते ब्रह्मलोके तु परान्तकाले परामृता परिमुच्यन्ति सर्वे दक्रं विवागं परमेस्य भूतं यत्पुण्डरीकं पुरमस्य सग्गस्तं तत्रापि तत्रं ददनं विभोगस्तत्नियदन्त चतुर्भाषितव्यं यो वेदादौ स्वरप्रोक्षो वेदान्ते स प्रतिष्ठितः तस्य प्रगतलीलयः परस्य महेश्वरः श्री महानंदिकेश्वर स्वामिने नमः वेदपुष्प मंत्रपुष्पांजलिं समर्पयामि ओम चतुर्वेद प्रिये चतुर्वेदमवधारय ओम अग्निमेले पुरोहितं यज्ञस्य देवमृत्वजं होदारं रत्नधादारं षेट्पोषेट्वा वायमस्तु वायमस्तु देवो विश्वविरा प्राच्यमागर्मणे अज्ञायाय नीकते घनानो अव्यजाजये हिरोधासस्ति पुरुषति तन्नो देवीरविष्टयावो भवन्त नीकते सय्योरविष्टबन्धुनः अदारत्तर्षपूर्णमासो व्याज्ञास्यामः प्रादाग्निहोत्रं भूत्वा अन्यपानप्रणीयं प्रणीय अग्ने गुण्वादयादे रणशोण्यमद्यं प्रणीयते आज्यं पुरुषमैशानं पुरोरं पुरस्पदं परमेघाक्षदं ब्रह्मा भिक्ताविक्तं शनाजरम् एकाकार समस्तलोकजनकं हेमाद्रिवानाचनं नागापाशकिरीटकुण्डदलं नागेन्द्रपुरुषोज्ज्वलं नागारण्यसमानकान्तिवदनं राजी